चरकसंहिता सूत्रस्थानं 27. अन्नपानविधि अध्यायः। अथातोऽन्नपानविधिमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। अथ मद्यवर्गः। प्रकृत्या मद्यमम्लोष्णम् अम्लैचोक्तं विपाकतः सर्वं सामान्यतस्तस्य विशेष उपदेक्ष्यते। कृशानां सक्तमूत्राणां ग्रहण्यर्शो विकारिणां सुरा प्रशस्ता वातघ्नि स्तन्यरक्तक्षयेषु च हिक्काश्वासप्रतिश्याय कासवर्चो ग्रहारुचौ वम्यानाः विबन्धेषु वातघ्निमदिरा हिता। शूलप्रवाहिकाटोपकफवातार्शसां हितः जगलो ग्राहिरूक्षोष्णः शोफघ्नो भक्तपाचनः। शोषार्शो ग्रहणी दोष पाण्डुरोगारुचिज्वरान् हन्त्यरिष्टः कफकृतान् रोगान् रोचनदीपनः। मुखप्रियः सुखमदः सुगन्धिर्बस्तिरोगनुत् जरणीयः परिणतो हृद्यो वर्ण्यश्च शार्करः। रोचनो दीपनो हृद्यः शोफार्शसां हितः स्नेहश्लेष्मविकारघ्नो वर्ण्यः पक्वरसो मतः। जरणीयो विबन्धघ्नः स्वरवर्णविशोधनः लेखनः शीतरसिको हितः शोफोदरार्शसाम्। सृष्टभिन्नशकृद्वातो गौडस्तर्पणदीपनः पाण्डुरोगव्रणहिता दीपनी चाक्षिकी मता। सुरासवस्तीव्रमदो वातघ्नो वदनप्रियः छेदी मध्वासवस्तीक्ष्णो मैरेयो मधुरो गुरुः। धातक्याभिषुतो हृद्यो रूक्षो रोचनदीपनः माध्वीकवन्नचात्युष्णो मृद्वीकेक्षुरसासवः। रोचनं दीपनं हृद्यं बल्यं पित्ताविरोधि च विबन्धघ्नं कफघ्नैः च मधुलघ्वल्पमारुतम्। सुरासमण्डा रूक्षोष्णा यवानां वातपित्तला गुर्वी जीर्यति विष्टभ्य श्लेष्मला तु मधुलिका। दीपनै जरणीयै च हृत्पाण्डुकृमिरोगनुत् ग्रहण्यर्शो हितं भेदि सौवीरकतुषोदकम्। दाहज्वरापहं स्पर्शात् पानाद्वातकफापहं विबन्धघ्नमवस्रंसि दीपनै चाम्लकाञ्जिकम्। प्रायशोऽभिनवं मद्यं गुरुदोषसमीरणं स्रोतसां शोधनै जीर्णं दीपनल्लघुरोचनम्। हर्षणं प्रीणनं मद्यं भयशोकश्रमापहं प्रागल्भ्यवीर्यप्रतिभा तुष्टिपुष्टिबलप्रदम्। सात्विकैर्विधिवद्युक्त्या पीतं स्यादमृतं यथा वर्गोऽयं सप्तमो मद्यमधिकृत्य प्रकीर्तितः। इति मद्यवर्गः सप्तमः। अथ जलवर्गः। जलमेकविधं सर्वं पतत्यैन्द्रन्नभस्तलात् तत्पतत्पतितं चैव देशकालावपेक्षते। खात्पतत् सोमवायवर्कैः स्पृष्टं कालानुवर्तिभिः शीतोष्णस्निग्धरूक्षाद्यैर्यथासन्नं महीगुणैः। शीतं शुचिशिवं मृष्टं विमलं लघुषड्गुणं प्रकृत्या दिव्यमुदकं भ्रष्टं पात्रमपेक्षते। श्वेते कषायं भवति पाण्डुरे स्यात्तु तिक्तकं कपिले क्षारसंसृष्टमूषरे लवणान्वितं। कटुपर्वतविस्तारे मधुरं कृष्णमृत्तिके एतत् षाड्गुण्यमाख्यातं महीस्थस्य जलस्य हि। तथाव्यक्तरसं विद्यादैन्द्रङ्कारं हिमै च यदन्तरीक्षात् पततीन्द्रसृष्टैश्चोक्तैश्च पात्रैः परिगृह्यतेऽम्भः तदैन्द्रमित्येव वदन्ति धीरा नरेन्द्रपेयं सलिलं प्रधानम्। ईषत्कषाय मधुरं सुसूक्ष्मं विशदं लघु अरूक्षमनभिषन्धि सर्वं पानीयमुत्तमम्। गुर्वभिषन्धि पानीयं वार्षिकं मधुरं नवं तनुलघ्वनभिषन्धि प्रायः शरदि वर्षति। तत्तु ये सुकुमाराः स्युः
स्निग्धभूयिष्ठभोजनाः तेषां भोज्ये च भक्ष्ये च लेह्ये पेये च शस्यते। हेमन्ते सलिलं स्निग्धं वृक्षं बलहितं गुरु किञ्चित्ततो लघुतरं शिशिरे कफवातजित्। कषायमधुरं रूक्षं विद्याद् वासन्तिकै जलं ग्रैष्मिकं त्वनभिषन्धि जलमित्येव निश्चयः। ऋतावृता विहाख्याताः सर्व एवाम्भसो गुणाः विभ्रान्तेषु तु कालेषु यत्प्रयच्छन्ति तोयदाः सलिलं तत्तु दोषाय युज्यते नात्र संशयः। राजभिराजमात्रैश्च सुकुमारैश्च मानवैः सुगृहीताः शरद्यापः प्रयोक्तव्या विशेषतः। नद्यः पाषाणविच्छिन्न विक्षुब्धाभिहतोदकाः हिमवत्प्रभवाः पथ्याः पुण्या देवर्षिसेविताः। नद्यः पाषाणसिकता वाहिन्यो विमलोदकाः मलयप्रभवा याश्च ज्वलन्तास्वमृतोपमम्। पश्चिमाभिमुखा याश्च पथ्यास्ता निर्मलोदकाः प्रायो मृदुवः गुर्व्यो याश्च पूर्वसमुद्रगाः। पारियत्रभवा याश्च विन्ध्यसह्यभवाश्च याः शिरोहृद्रोगकुष्ठानां ता हेतुः श्लीपदस्य च। वसुधाकीटसर्पाखुमलसन्दूषितोदकाः वर्षाजलवहा नद्यः सर्वदोषसमीरणाः। वापीकूपतडागोत्ससरः प्रस्रवणादिषु आनूपशैलधन्वानां गुणदोषैर्विभावयेत्। पिच्छिलं कृमिलं क्लिन्नं पर्णशैवालकर्दमैः विवर्णं विरसं सान्द्रं दुर्गन्धं न हितै जलम्। विस्रन्त्रिदोषं लवणम् अम्बुयद्वरुणालयम् इत्यम्बुवर्गः प्रोक्तोऽयमष्टमः सुविनिश्चितः इति जलवर्गोऽष्टमः। अथ गोरसवर्गः। स्वादुशीतं मृदुस्निग्धं बहलं श्लक्ष्णपिच्छिलं गुरुमन्दं प्रसन्नै च गव्यं दशगुणं पयः। तदेवं गुणमेवौजः सामान्यादभिवर्धयेत् प्रवरै जीवनीयानां क्षीरमुक्तं रसायनम्। महिषीणां गुरुतरं गव्याच्छीततरं पयः स्नेहान्यूनमनिद्राय हितमत्यग्नये च तत्। रूक्षोष्णं क्षीरमुष्टीणामीषत्सलवणं लघु शस्तं वातकफानाः कृमिशोफोदरार्शसाम्। बल्यं स्थैर्यकरं सर्वमुष्णैचैकशफं पयः साम्लं सलवणं रूक्षं शाखावातहरं लघु। छागं कषायमधुरं शीतं ग्राहि पयो लघु रक्तपित्तातिसारघ्नं क्षयकासज्वरापहम्। हिक्काश्वासकरं तूष्णं पित्तश्लेष्मलमाविकं हस्तिनीनां पयोबल्यं गुरुस्थैर्यकरं परम्। जीवनं ब्रूहणं सात्म्यं स्नेहनं मानुषं पयः नावनं रक्तपित्ते च तर्पणैश्चाक्षिशूलिनाम्। रोचनं दीपनं वृषं स्नेहनं बलवर्धनं पाकेम्लमुष्णं वातघ्नं मङ्गल्यं ब्रूहणं दधि। पीनसे चातिसारे च शीतके विषमज्वरे अरुचौ मूत्रकृच्छ्रे च कार्श्ये च दधि शस्यते। शरद्ग्रीष्मवसन्तेषु प्रायशो दधिगर्हितं रक्तपित्तकफोत्थेषु विकारेष्वहितै च तत्। त्रिदोषं मन्दकै जातं वातघ्नं दधि शुक्रलः सरः श्लेष्मानिलघ्नस्तु मण्डः स्रोतो विशोधनः। शोफार्शो ग्रहणी दोष मूत्रग्रहोदरारुचौ स्नेहव्यापदि पाण्डुत्वे तक्रं दद्याद्गरेषु च। सङ्ग्राहि दीपनं हृद्यं नवनीतं नवोद्धृतं ग्रहण्यर्शो विकारघ्नमर्दितारुचिनाशनम्। स्मृतिबुद्ध्यग्निशुक्रौजः कफमेदो विवर्धनं वातपित्तविषोन्माद शोषालक्ष्मीज्वरापहम्। सर्वस्नेहोत्तमं शीतं मधुरं रसपाकयोः
सहस्रवीर्यं विधिभिर्घृतं कर्म सहस्रकृत् मदापस्मारमूर्च्छाय शोषोन्मादगरज्वरान् योनिकर्णशिरः शूलं घृतं जीर्णमपोहति सर्पेष्यजावि महिषी क्षीरवत् स्वानि निर्दिशेत् पीयूषो मोरटै चैव किलाटा विविधाश्च ये दीप्ताग्नीनामनिद्राणां सर्व एव सुखप्रदाः गुरवस्तर्पणा वृषा ब्रूहणा पवनापहाः विशदा गुरवो रूक्षा ग्राहिणस्तक्रपिण्डकाः गोरसानामयं वर्गो नवमः परिकीर्तितः इति गोरसवर्गो नवमः। अथ इक्षुवर्गः। वृषः शीतः सरस्निग्धो ब्रूहणो मधुरो रसः श्लेष्मलो भक्षितस्येक्षोर्यान्त्रिकस्तु विदह्यते शैत्यात् प्रसादान् माधुर्यात् पौण्ड्रकाद्वंशको वरः प्रभूतकृमिमज्जासृ मेदो मांसकरो गुडः क्षुद्रो गुडश्चतुर्भाग त्रिभागार्धावशेषितः रसो गुरुर्यथा पूर्वं धौतः स्वल्पमलो गुडः ततो मत्स्यण्डिकाखण्ड शर्करा विमलाः परं यथा यथैषां वैमल्यं भवेच्छैत्यं तथा तथा वृषाक्षीणक्षतहिता सस्नेहा गुडशर्करा कषायमधुरा शीता सतिक्ता यासशर्करा रूक्षा वम्यति सारघ्नी छेदनी मधुशर्करा तृष्णासृक्पित्तदाहेषु प्रशस्ताः सर्वशर्कराः माक्षिकं भ्रामरं क्षौद्रं पौत्तिकं मधुजातयः माक्षिकं प्रवरं तेषां विशेषाद् भ्रामरं गुरु माक्षिकं तैलवर्णं स्याद्घृतवर्णं तु पौत्तिकं क्षौद्रं कपिलवर्णं स्याच्छ्वेतं भ्रामरमुच्यते वातलं गुरुशीतं च रक्तपित्तकफापहं सन्धातृच्छेदनं रूक्षं कषायं मधुरं मधु हन्यान्मधूष्णमुष्णार्तमथवा सविषान्वयात् गुरुरूक्षकषायत्वाच्छैत्याच्चाल्पं हितं मधु नातः कष्टतमं किञ्चित् मध्वामात्तद्धि मानवम् उपक्रमविरोधित्वात् सद्यो हन्याद्यथा विषम् आमे सोष्णा क्रियाकार्या सा मध्वामे विरुध्यते मध्वामं दारुणं तस्मात् सद्यो हन्याद्यथा विषम् नानाद्रव्यात्मकत्वाच्च योगवाहि परं मधु इतीक्षुविकृतिप्रायो वर्गोऽयं दशमो मतः इतीक्षुवर्गो दशमः।